I humbly request all our intellects and all our devotees come together, think rightly, be pertinent, and go for eco-friendly Ganapati. And it's better to make image from our own hands. Through our own work, if we make the image, however ugly or however crude it may be, that will be very beautiful, because in the Agamas it is said, Uttamam Swarjitam Pushpam, Uttamam Uttama Swanirmita Murti. He who prepares the idol himself, he will be preparing the best one, and his worship is the best. Namaskar. Shri Ganapatistavaha. अजं निर्विकल्पं निराकारमेकं निरानन्दमानन्दमद्वैतपूर्णं परं निर्गुणं निर्विशेषं निरीहं परब्रह्मरूपं गणेशं भजेम। गुणातीतमानं चिदानन्दरूपं चिदाभासकं सर्वगं ज्ञानगम्यं मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजेम। जगत्कारणं कारणज्ञानरूपं सुरादिं सुखादिं गुणेशं गणेशं जगद्व्यापिनं विश्ववन्द्यं सुरेशं परब्रह्मरूपं गणेशं भजेम। रजो योगतो ब्रह्मरूपं श्रुतिज्ञं सदा कार्यसक्तं हृदाचिन्त्यरूपं जगत्कारणं सर्वविद्यानिदानं परब्रह्मरूपं गणेशं भजेम। सदा सत्ययोग्यं मुदा क्रीडमानं सुरारीन्हरन्तं जगत्पालयन्तं अनेकावतारं निजज्ञानहारं सदा विश्वरूपं गणेशं नमामः। तमोयोगिनं रुद्ररूपं त्रिनेत्रं जगद्धारकं तारकं ज्ञानहेतुम् अनेकागमै स्वं जनं बोधयन्तं सदा सर्वरूपं गणेशं नमामः। नमः स्तोमहारं जनाज्ञानहरं त्रयोवेदसारं परब्रह्मसारं मुनिज्ञानकारं विदूरे विकारं सदा ब्रह्मरूपं गणेशं नमामः। निजैरोषधीस्तर्पयन्तं कराद्यैः सुरौघान् कलाभिः सुधास्राविणीभिः दिनेशांशु सन्तापहारं द्विजेशं शशाङ्कस्वरूपं गणेशं नमामः। प्रकाशस्वरूपं नमो वायुरूपं विकारादिहेतुं कलाभारभूतम् अनेकक्रियानेकशक्तिस्वरूपं सदा शक्तिरूपं गणेशं नमामः। प्रधानस्वरूपं महातत्त्वरूपं धराचारिरूपं दिगीशादिरूपम् असत्सत्स्वरूपं जगद्धेतुरूपं सदा विश्वरूपं गणेशं नताः स्मः। त्वदीये मनः स्थापयेदङ्घ्रियुग्मे जनो विघ्नसङ्घातपीडां लभेत लसत्सूर्यबिम्बे विशाले स्थितोऽयं जनोध्वान्तपीडां कथं वा लभेत।
वयं भ्रामिताः सर्वथा ज्ञानयोगादलब्धास्तवाङ्घ्रिं बहून् वर्षपूगान् इदानीमवाप्तस्तवैव प्रसादात् प्रपन्नान् सदा पाहि विश्वम्भरद्य। एवं स्तुतो गणेशस्तु सन्तुष्टो भून्महामुने कृपया परयोपेतोऽभिधातुमुपचक्रमे। स्वस्ति श्री ऋषिकृतो गणपतिस्तव सम्पूर्णम्।